सामान्यतया आधुनिकैः सह यदा सम्भाषणं भवति, विशेषतया तान्त्रिकं शिक्षणं ये गृह्णन्ति, टेक्नालजि सम्बद्धं शिक्षणं ये गृह्णन्ति, तेषां मनसि केचन प्रश्नाः भवन्ति इति अहम् अनुभूतवान्। प्रश्नः नाम संस्कृतस्य का आवश्यकता इति। किमर्थं संस्कृतं पठनीयम्? यतोहि तेषां कुत्रापि अभ्यासक्रमे सिलेबस् मध्ये संस्कृतं न भवति, तर्हि तत् किमर्थं पुनः पठनीयम् इति प्रश्नः तान् बाधते। वस्तुतः अहं तान् उद्दिश्य पुनः प्रश्नं प्रष्टुम् इच्छामि। कः प्रश्नः? संस्कृतं किमर्थं न आवश्यकम् इति। तस्य उत्तरं ते दातुं न शक्नुवन्ति। यः केनचित् सह सम्भाषणं प्रवर्तमानम् आसीत्, सः उक्तवान्, भारतीयाः युवानः विदेशं गच्छन्ति। किं पठितुम् इत्युक्ते वैद्यकीयं शास्त्रं पठितुं गच्छन्ति। यूक्रेन् गच्छन्ति, रशिया देशं गच्छन्ति, कुत्रापि गच्छन्ति। तत्रत्यं वैद्यकीयं शिक्षणं बहु समीचीनम् इति कारणेन गच्छन्ति। स्वाभाविकतया प्रश्नः कृतः, तर्हि तत्र भवान् तां भाषां तु न जानाति, तत्रत्यां भाषां न जानाति, कथं भवान् पठति? ते किम् आङ्ग्लभाषया पाठयन्ति, इङ्ग्लिश् भाषया? न, ते इङ्ग्लिश् भाषया न पाठयन्ति। रशियां गच्छति, तत्रत्य भाषया पाठयन्ति। भवान् रशियन् जानाति वा? न जानामि। कथं तर्हि संवादः कथं भवति? भवान् विषयं कथम् अवगच्छति? तदा ते छात्राः वदन्ति, 5 वर्षाणाम् अभ्यासक्रमे प्रथमवर्षं तेषां भाषां पाठयितुं ते स्वीकुर्वन्ति। 1 वर्षं तत्रत्या भाषा पठनीया। तदनन्तरम् अवशिष्टेषु 4 वर्षेषु तया भाषया वैद्यकीयं शिक्षणं प्राप्तव्यं। नूतनं किमपि न वदामि, वास्तविकी स्थितिः एषा अस्ति। सहस्रशः जनाः इतः तत्र गत्वा तत्रत्यां भाषाम् अधीत्य पुनः वैद्यकीयशास्त्रम् अधीयते। एवं स्थितौ वैद्यकीयशास्त्रस्य आङ्ग्लभाषायाः च कः सम्बन्धः? वस्तुतः कोऽपि सम्बन्धः नास्ति। पठनीयः विषयः कः? वैद्यकीयं शास्त्रम्। उदाहरणार्थम् अहं वदामि, तदर्थं ते तां भाषाम् अधीत्य अपि सङ्कोचं न अनुभवन्ति। अपरं तस्याः भाषायाः, चिन्तयतु, रशियन् भाषा इति अस्ति, तस्याः भाषायाः उपयोगः एतस्य नूतनतया जातस्य वैद्यस्य जीवने समग्रे कुत्र भवति? कुत्रापि न भवति। सः रुग्णैः सह रशियन् भाषया सम्भाषणं न करिष्यति। सः करिष्यति कया भाषया? यत्र तस्य चिकित्सालयः अस्ति तया भाषया। आन्ध्रप्रदेशे अस्ति चेत् तेलुगुभाषया वदेत्, केरलं गच्छति चेत् मलयाळी भाषया वदेत्, बहु मल्टि एतादृश नगरेषु अस्ति चेत् आङ्ग्लभाषया वा वदेत्। तर्हि पठिता भाषा, व्यवहारभाषा, तयोः व्यत्यासः तु अस्ति। किन्तु अहं यूक्रेन् मध्ये पठितवान्, अहं रशिया देशे पठितवान् इति एकं गौरवं प्राप्तुं सः महता प्रयत्नेन यतमानः भवति इति वास्तविकी स्थितिः। तत्र तस्य मनसि सः प्रश्नः न भवति, अहं किमर्थं तां भाषां पठन् अस्मि? तर्हि संस्कृतविषये सः प्रश्नः किमर्थम् उद्भवति इत्युक्ते तस्याः भाषायाः भाषात्वं यदस्ति तद् समाजे न दृश्यते। तया भाषया, तत्रत्या देशस्य भाषया यदा ते तं विषयं पठन्ति, तदा भाषा किमर्थं पठनीया? रशियन् भाषाविषये प्रीतिः अस्ति इति कारणेन न पठ्यते सा। तद्विना अग्रे 4 वर्षाणि पठनं न भवति इति कारणेन पठति। अनिवार्यता इति कारणेन पठ्यते संस्कृतं। तच्च भाषारूपेण कियता प्रमाणेन इति प्रश्नः अस्ति एव। भाषायाः सौन्दर्यं वा, भाषायाः सूक्ष्मता वा, भाषायाः पौर्वापर्यं वा, भाषायाः इतिहासः वा, भाषायाः उपयोगः वा इत्यादीन् अंशान् ते न पठन्ति, न च पाठ्यन्ते। तथापि अनिवार्यता कोटौ अन्तर्भवति इति कारणेन ते तां भाषाम् अधीयते, ततः अग्रे गच्छन्ति। संस्कृतं तावत् अनिवार्यकोटौ कुत्रापि नान्तर्भवति इति कारणेन वयं न पठामः इति वास्तविकी स्थितिः। अस्तु नाम अभ्यासक्रमे नास्ति, अभ्यासक्रमे तु बहवः विषयाः न सन्ति, तर्हि किं वयं तान् न पठामः? अत्यन्तं प्रयत्नेन समयं परिकल्प्य वयं तान् अंशान् पठामः एव। किमर्थं? तत्र हृदयस्य स्पर्शः अस्ति, वयम् इच्छामः इति कारणेन पठामः। यथा मुम्बै IIT अस्ति, तथा बह्व्यः IIT संस्थाः सन्ति।
बहुत्र प्रवासः जातः, तत्रत्याः जनाः समयं परिकल्प्य अन्यत् किमपि पठन्तः दृश्यन्ते। यत् सिलेबस् इत्यनेन सह कुत्रापि साम्यं न आवहति। किमर्थं पठ्यते? हृदयसम्बन्धः अस्ति इति कारणेन पठ्यते। अस्य उपयोगः कोऽपि अस्ति वा इति कोऽपि न पृच्छति। अहम् इच्छामि अतः पठामि। तर्हि अपरः अंशः, संस्कृतम् अहम् इच्छामि इति भावः जनेषु नास्ति अथवा अल्पेन प्रमाणेन अस्ति इति कारणेन जनाः संस्कृतं न पठन्ति। प्रथमः अंशः अनिवार्यता नास्ति। द्वितीयः अंशः तत्र रुचिः अस्ति इति बोधः अपि तेषां नास्ति। प्रथमभागस्य निराकरणम् अस्मदस्ते नास्ति। संस्कृतम् अनिवार्यतया पाठ्यते इति वक्तुं वयं न शक्नुमः। अस्माकं तु स्पष्टा धारणा अस्ति, संस्कृतं कदापि अनिवार्यं न भवेत्। अनिवार्यं भवति चेत् संस्कृतं नष्टं भविष्यति। तद् उपलब्धं भवेत्। तद्यदि उपलब्धं भवति तर्हि जनाः पठिष्यन्ति। अपरम् उदाहरणं वदामि। सङ्गीतम् इति कश्चन विषयः। सङ्गीतं विषयः भवितुमर्हति वा? मां पृच्छति चेत् अहं वदामि अशक्यं। यतोहि सङ्गीतस्य कापि सीमा नास्ति। द स्काई इज ऑल्सो नॉट अ लिमिट। किन्तु तथापि सङ्गीतं विषयरूपेण पाठ्यते। प्रथमवर्षस्य सिलेबस्, द्वितीयवर्षस्य सिलेबस्, तृतीयवर्षस्य सिलेबस् इति कृत्वा पाठ्यते इति कारणेन जनाः सङ्गीतविषयं स्वीकृत्य पदवीं प्राप्नुवन्ति। सङ्गीतं प्राप्नुवन्ति वा? न प्राप्नुवन्ति। ग्रामीणभागं गच्छन्तु, वनवासीप्रदेशं गच्छन्तु, ते सङ्गीतं जानन्ति। तेषां समीपे डिग्री न भवति, किन्तु तेषां सङ्गीतं मनः ह्लादयति, मनसि प्रसन्नतां जनयति। उदाहरणानन्तरं पश्यामः, क्रीडा। क्रीडा इति विषयः सिलेबस् विषयः कथं भवति? क्रीडा तु अत्यन्तम् उत्साहं जनयन् कश्चन विषयः अस्ति। किन्तु यदा आरभ्य गूगल् कर्तुं शक्नुवन्ति, ज्येष्ठान् अनुभविनः जनाः प्रष्टुं शक्नुवन्ति, यदा आरभ्य BPED अभ्यासक्रमः आरब्धः, बैचलर् आफ् फिजिकल् एजुकेशन्, तदा आरभ्य क्रीडायाः दुस्थितिः अस्ति। प्रसादमहोदय अथवा एते सर्वेपि ज्येष्ठाः सन्ति। अस्माकं बाल्यकाले यदि पश्यामः, क्रीडायाः कदाचित् एकं पीरियड् भवति स्म। तत्र मुक्ततया त्यज्यते स्म। यत्किमपि कुर्वन्तु, नाशयन्तु, वस्त्राणां नाशं करोतु, यत्किमपि करोतु, कुत्रापि क्रीडन्तु, समस्या नास्ति। तदा जनाः क्रीडायाः आनन्दं स्वीकुर्वन्ति स्म। इदानीं यदा क्रीडायाः अभ्यासक्रमः रचितः, तदा प्रथमकार्यं किं? ट्रैक् सूट् स्वीकरोतु, अमुक् कम्पनी बूट् स्वीकरोतु, अमुक् कैप् स्वीकरोतु, स्वेट् बैंड् भवतु, एतद् भवतु, तद् भवतु, अमुक् कम्पनी सैकल् एव भवेत्, अमुक् कम्पनी वालीबाल् एव भवेत्। तस्य कोऽपि सम्बन्धः नास्ति। अहं तु अत्यन्तं ग्रामीणः जनः। अस्माकं समीपे तु कन्दुकमिति तत्त्वमेव न भवति स्म। किं करणीयं? पुरातनानि वस्त्राणि गृहे भवन्ति, तानि एकैकस्य उपरि बद्ध्वा वयं कन्दुकं कृत्वा क्रीडामः। तद् BPED मध्ये कुत्रापि नास्ति। तस्य आनन्दः एव वर्णयितुं न शक्यः। क्रीडा आसीत् वा न वा? क्रीडा आसीदेव। सा क्रीडा सर्वान् बद्ध्वा स्थापयति स्म। इदानीं क्रीडा किमर्थं क्रियते? स्पर्धार्थं क्रियते, पारितोषिकार्थं क्रियते, विजयं प्राप्तुं क्रियते, प्रसिद्धिं प्राप्तुं वयं सर्वे कुर्मः। अतः क्रीडायाः क्रीडात्वं समाप्तं। यदा संस्कृतमपि विषयरूपेण आगतं, तदा तस्य संस्कृतत्वं समाप्तम् इति अनुभवः अस्ति। यदा संस्कृतं विषयरूपेण आगतं, तदा तस्य विषये यः आदरः अस्ति, तस्य या सूक्ष्मता अस्ति, सा गता। सामान्यतया यदा अभ्यासक्रमः पठ्यते, तत्र शब्दद्वयस्य प्रयोगः भवति। एकः प्रयोगः अस्ति टु स्टडी एण्ड् द्वितीयः शब्दः अस्ति टु प्रिपेर्। यदा विषयः प्रियविषयरूपेण आगच्छति, तदा वी यूस् टु स्टडी, एण्ड् यदा विषयः परीक्षारूपेण आगच्छति, सब्जेक्ट् रूपेण आगच्छति, सिलेबस् रूपेण आगच्छति, तदा वी यूस् टु प्रिपेर्। सम्यक् अस्ति वा नास्ति? यदा विषयः पठ्यते, अधीतः भवति, तदा परीक्षायामपि लेखनं सुलभं भवति। बट् वैस् वर्सा इस् नाट् ट्रू। यदा प्रिपेर् भवति, तदा ज्ञानं न प्राप्यते। ज्ञानं प्राप्तं चेत् परीक्षायाम् अङ्कः प्राप्तुं शक्यः, संशयः नास्ति। सो एस् वैस् वर्सा इस् नाट् ट्रू, why should we prepare? We should study. And unfortunately, संस्कृतं स्टडी निमित्तं बहुत्र उपलब्धं नास्ति इति कारणेन जनाः न पठन्ति। संस्कृतभारत्याः गतानां 43 वर्षाणाम् अनुभवः अस्ति।
यत्र यत्र संस्कृतम् उपलब्धमस्ति तत्र तत्र जनाः अत्यन्तम् आनन्देन पठन्तः दृश्यन्ते। IITs तन्मध्ये एकम् उदाहरणं। हाई प्रोफैल् जनाः अपि संस्कृतं पठन्ति, अत्यन्तं झुग्गी-झोपडी मध्ये निवसन्तः जनाः अपि संस्कृतं पठन्ति। तयोः द्वयोः जीवनस्तरः भिन्नः। संस्कृतविषये या प्रीतिः अस्ति तस्य समानस्तरः अस्ति। आ काश्मीरम्, आ कन्याकुमारी, आ गुजरातम्, आ गुवाहाटी, एषः शिक्षणविषये यः प्रीतिस्तरः अस्ति सः समानः दृश्यते। अतः संस्कृतं भाषारूपेण यावत्पर्यन्तम् उपलब्धं न भवति तावत्पर्यन्तं संस्कृतम् अग्रे न गच्छति। तर्हि भाषारूपेण पठामः चेत् तेन के लाभाः सम्भवन्ति इत्युक्ते भाषात्वम् अस्माभिः प्राप्तं चेत् तया भाषया वयं यं कमपि ग्रन्थं पठितुं शक्नुमः। उदाहरणं पश्यामः। चिन्तयतु, अस्माकम् अभ्यासक्रमे कश्चन ग्रन्थः अस्ति, अत्यन्तं सरलः प्रसिद्धः ग्रन्थः वेदान्तसारः इति कश्चन ग्रन्थः अस्ति। वेदान्तस्य सः प्रमाणग्रन्थः इति उच्यते। अत्यन्तं लघु आकारः ग्रन्थः सः, किन्तु वेदान्ततत्त्वस्य सामान्यपरिचयः तेन ग्रन्थेन कार्यते। अथवा न्यायशास्त्रस्य अत्यन्तं मूलभूतः ग्रन्थः, अत्यन्तं लघ्वाकारः ग्रन्थः अस्ति तर्कसङ्ग्रहः। व्याकरणस्य कश्चन ग्रन्थः अस्ति लघुसिद्धान्तकौमुदी। अहम् अत्यन्तं लघून् ग्रन्थान् उल्लिखन् अस्मि। एते ग्रन्थाः किमर्थं लिखिताः यदि तेषां प्रस्तावनायां पश्यामः तर्हि तर्कसङ्ग्रहलेखने अन्नंभट्टः वदति बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। किमर्थं क्रियते? बालानां सुखबोधाय। अस्माकं MA सिलेबस् मध्ये आसीत्। विषयः अवगतो वा? पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदी इति वदामः। पाणिनीयः प्रवेशः कदा भवेत्? LKG मध्ये भवेत् वस्तुतः। तद् MA मध्ये ततः कश्चन भागः दीयते। सो डिफरेन्स् बिट्वीन् टु स्टडी एंड टु प्रिपेयर अहं वदन् अस्मि। यदा लघुसिद्धान्तकौमुद्याः एकं प्रकरणं सिलेबस् मध्ये भवति तदापि सः न पठति, सः परीक्षार्थं शिक्षकं गत्वा पृच्छति, महोदय इम्पोर्टेण्ट्, वेरी इम्पोर्टेण्ट्, वेरी वेरी इम्पोर्टेण्ट् सूत्राणि वदतु। कारणं सः तस्य रसं न जानाति। यदा सः अवगच्छेत् अत्र यः आनन्दः अस्ति व्याकरणेपि आनन्दः अस्ति इति, जनाः व्याकरणे कुत्र आनन्दः अस्ति? मृतविषयः एव सः। यदा श्रद्धाञ्जलिसभायां बलात् श्रद्धाञ्जलिः दीयते, बलात् श्रद्धा दर्श्यते, तथा व्याकरणविषये बलात् श्रद्धा दर्श्यते। सः तु अत्यन्तं कठिनः गभीरः क्लिष्टः विषयः निश्चयेन नास्ति। व्याकरणसदृशः विषयः साहित्यमपि नास्ति। व्याकरणे प्रतिपदम् आनन्दः अस्ति। यदा वयं पश्यामः तदा ओह् इति भवति प्रतिपदम्। इदानीं काचित् चर्चा प्रचलन्ती आसीत्। वयं विनोदेन वदामः पाणिनेः बुद्धिः इति एकं नासीत्, अन्यत् सर्वम् आसीत्। किमर्थं? नन्दति इति अस्ति, बालः नन्दन्ति इति अस्ति। तस्य धातुः कः इति पृच्छति चेत् पाणिनिमहर्षिः टुनदि समृद्धौ इति वदति। यः टु किमर्थम् आगतः? बुद्धिः आसीत् वा तस्य पाणिनेः इति किमर्थं टु स्थापितवान्? करोति इति अस्ति। का धातुः? कृ धातुः इति वदतु। न, पाणिनिः डुक्रुयि करणे इति वदतु। डु किमर्थम् आवश्यकः? टु किमर्थम् आवश्यकः? नी किमर्थम् आवश्यकः? पाणिनिः मूर्खः नास्ति, अस्माकं बुद्धिः नास्ति वस्तुतः। सः वदति अहं यान् काश्चन अनुबन्धान् तत्र स्थापितवान् उपदेशे, धातुषु वा भवतु, अन्येषु स्थानेषु वा भवतु, प्रत्याहारेषु वा भवतु, तस्य सर्वस्य कश्चन उपयोगः अस्ति भविष्यत्काले। तदर्थं सः तत् स्थापितवान्। यदा वयम् एतद् अवगच्छामः तदा डुक्रुयिकरणे इत्यत्र डु विषये अस्माकं श्रद्धा भवति। ओह, डु इत्युक्ते तत्र तस्य उपयोगः भवति। डुपचष्पाके, डुक्रुयिकरणे उभयपदीनां दर्शनार्थम् एतादृशानां प्रिफिक्स् वा सफिक्स् वा अक्षराणाम् उपयोगं सः कृतवान्। विना कारणं न कृतवान्। किमपि तस्य कार्यं नास्ति, ततः द्वितीयस्थाने डु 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 लिखामि इति नास्ति। विषयः अवगतः खलु? एतद् यदा वयं पश्यामः तदा आनन्दः भवति, आनन्दातिशयः भवति। वदति कापि समस्या नास्ति। वि इति वदति चेत् तदा परस्मैपदी न भवति, अनुक्षणम् आत्मनेपदीत्वं भवति। विवदेते इति भवति। तस्य अर्थः सम्भाषणं करोति न, कलहं करोति इति अर्थः। केन परिवर्तितम्? एकेन उपसर्गेण परिवर्तितं। तत्र आनन्दः अस्ति वा टेन्शन् अस्ति वा? सुखमस्ति वा नास्ति? उपसर्गेण धात्वर्थो बलादन्यत्र नीयते इति श्लोकं कण्ठस्थीकृत्य परीक्षायां लेखनं भिन्नं।
तत्रत्यम् अर्थम् अवगत्य यदा वयम् अग्रे गच्छामः तदा कियान् आनन्दः अस्ति। कालः कथं परिवर्तितः भवति, अर्थः कथं परिवर्तितः भवति, व्याकरणे उक्ताः विषयाः भिन्नाः, महाकवीनां प्रयोगेषु यदा वयं तत् पश्यामः तदा अहो आनन्दः। कालिदासः कुतश्चिदपि कमपि धातुम् आनीय कस्मिन् अर्थे प्रयुक्तवान् भवति, वयं ततः कदाचित् आनन्दमपि प्राप्नुमः, भिन्नप्रकारम् अनुभवमपि प्राप्नुमः। सामान्यतया संस्कृतक्षेत्रे कश्चन प्रयोगः अस्ति खलु, ज्येष्ठः आगच्छति, ओ भवन्तः आगच्छन्तु, मां यदा जनाः वदन्ति भवन्तः कथं सन्ति, के, अहं तु एकः एव अस्मि खलु, कथं भवन्तः इति वदति, विनोदेन वदामि अहं तान्, न भवान् कथमस्ति, अहं सम्यक् अस्मि, चिन्ता न, भवन्तः कुतः आगतः, बहुवचनं किमर्थं करणीयं, कुतश्चित् आगतं तत्, केनचित् मूर्खेण सा परम्परा आरब्धा, सर्वत्र तस्य आवश्यकता नास्ति। यदि भवति द्विवचनैकवचने बहुषु बहुवचनम् इति सूत्राणि निरर्थकानि भवन्ति वा न पाणिनेः, आवश्यकता नास्ति। आदरार्थे बहुवचनं न, आदरार्थे मनसि प्रीतिः भवतु, पर्याप्तं। भवन्तः आगच्छन्तु मूर्खः इति मनसि वदति चेत् प्रयोजनं नास्ति। तर्हि भवान् शब्दः त्वं शब्दः इति अस्ति, तयोः भेदाः कुत्र अस्ति, रूपे अस्ति, अन्यत्र नास्ति। प्रमाणं किं, बहूनि प्रमाणानि, कालिदासं पठतु, बहूनि प्रमाणानि दृश्यन्ते। रघुवंशे सः वदति, सत्वं निवर्तस्व विहाय लज्जां गुरौ भवान् दर्शित छात्रवृत्तिः इति वदति। एकमेव वाक्यम् एकस्य श्लोकस्य, किं वदति, सत्वं निवर्तस्व विहाय लज्जां गुरौ भवान् दर्शित छात्रवृत्तिः इति वदति। एकस्मिन् वाक्ये एकः जनः एकमेव जनम् उद्दिश्य त्वमपि प्रयुक्ते भवान् अपि प्रयुक्ते, तर्हि तयोः द्वयोः अर्थभेदः अभवत् वा, नास्ति इति अस्ति। भगवद्गीतायामस्ति, संज्ञार्थन्तान् ब्रवीमि ते, ते इत्युक्ते तव इति अर्थः, विश्वशब्दस्य प्रयोगः, षष्ठी विभक्ति, तव ते इति। तत्त्वग्रे यत्र किं, संज्ञार्थं तान् ब्रवीमि ते, अनन्तरं किं भवति, भवान् भीष्मश्च कर्णश्च। दुर्योधनः एव वदन् अस्ति द्रोणाचार्यम् उद्दिश्य, किं वदति, स्वगुरुं वदति, संज्ञार्थं तान् ब्रवीमि ते, भवान् भीष्मश्च कर्णश्च इत्युक्ते विश्वशब्दस्य भवच्छब्दस्य च अर्थदृष्ट्या भेदः नास्ति। अहम् उदाहरणद्वयमेव उक्तवान्, शताधिक उदाहरणानि अस्माभिः काव्येषु प्राप्तुं शक्यानि। किमर्थम् एतत् उच्यमानमस्ति इत्युक्ते, एतत् सर्वं यदा वयम् अवगच्छामः तदा संस्कृतं रञ्जकः विषयः इति भाति। एकैकं शब्दं पठामः, आह्, सः आह् इति आनन्दः आदिनम् अस्मान् सुखिनः स्थापयितुं शक्नोति। अतः संस्कृतं विषयरूपेण न भाषारूपेण पठनीयम् इति अस्माकम् अपेक्षा। सा च भाषा सरला वा कठिना वा, अस्माकं किं मतम् अत्र उपस्थितानां, यः कोऽपि वक्तुं, प्रसाद् महोदयपि उत्तरं वदति चेत् मम सन्तोषाय भवेत्। उभयमपि सत्यं। वस्तुतः कापि भाषा कठिना न भवति। भाषायाः रूपद्वयं भवति, एकं भवति परिचितम्, एकं भवति अपरिचितम्। काव्यायाः मातृभाषा तेलुगु अस्ति, तेलुगुभाषा सरला वा कठिना वा, वदतु। कठिना इति वदति चेत् ताडयिष्यति सा, बाल्यकालतः वदन्ति अस्ति इति कथं कठिना, कठिना न भवति, परिचिता वा भवति अपरिचिता वा भवति। इदानीं कोर्कु इति भाषा अस्ति, श्रुतवन्तः वा नाम, चिखल्दरायां ये मेळघाट् इत्यादि स्थानेषु ये वनवासी बान्धवाः सन्ति तेषां भाषा कोर्कु भाषा अस्ति। सा कठिना वा सरला वा, परिचिता वा अपरिचिता वा इति प्रष्टव्यं, तावदेव। यदा वयं तत्र गत्वा पृच्छामः, ते सम्भाषणं यदा कुर्वन्ति तदा हरि ओम् अहं न जानामि, द्वित्राणि दिनानि तिष्ठतु, आं जिबुछुच् इति पृच्छन्ति। प्रथमदिने भवान् किम् उक्तवान् पुनः वदतु, कालीं दत्तवान् इति भायः, सः भवतः नाम पृष्टवान् भवति, भवतः नाम किम् इत्येव सः आं जिबुछुच् इति पृच्छति। तर्हि सा इदानीम् एतद् वाक्यं यदा सः शृणोति तदा किं, हा एतत् वाक्यम् अहं जानामि, ह्यः पर्यन्तं तदेव कठिनम् इति उक्तवान्, न इदानीम् एतत् कठिनं न, एतत् सरलम्, अग्रे अन्यत् सर्वं कठिनं, सरलं वा कठिनं वा न, परिचितं वा अपरिचितं वा भवति। संस्कृतस्य परिचितरूपं यावद् अधिकं स्वजीवने प्रविशेत् तावत् सा भाषा सरलतां प्राप्नुयात् इति अपेक्षा अस्ति। अतः अत्र उपस्थितः वयम्, अहं भवतः सर्वान् उद्दिश्य वक्तुम् इच्छामि, तद् यद् संस्कृतस्य स्वरूपमस्ति
यद्वयं जनान् परिचाययितुम् इच्छामः तस्य वर्धनं वयं कर्तुं शक्नुमः वा? अस्माकं सम्पर्कम् आगतवन्तः जनाः संस्कृतं परिचितं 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 परिचितम् इति वदन्तः बहूनि वाक्यानि शृणुयुः, बहूनि वाक्यानि अवगच्छेयुः इति कुर्मः चेत् अपरिचितभागः न्यूनः न्यूनः जायमानः भवेत्, परिचितभागः वर्धमानः भवेत्, तेन संस्कृतं सरलम् इति भावन्ते प्राप्नुयुः। तस्य आवश्यकता अस्ति वा इति चेत् आम् इति वदामि, अनिवार्यता अस्ति। यतोहि यथा वयम् अद्यतनं विषयं चिन्तितवन्तः, संस्कृतं नीड् आफ् टुमारो अत्यन्तम् आवश्यकमस्ति। यदि वयं सर्वेक्षणं कुर्मः, अस्माभिः करणीयं नास्ति, गूगल् अङ्कल् कृतवान् अस्ति आल्रेडि, जगति विद्यमानाः अत्यन्तं ज्वलन्त्याः समस्याः काः इति यदि पृच्छामः, विचित्राः समस्याः सन्ति। एषा समस्या नास्ति, एषा समस्या नास्ति, समस्या अस्ति मानवे जायमानानि परिवर्तनानि। तथाकथितप्रगतदेशेषु, अमेरिका सदृशेषु देशेषु यदि तत्रत्यं जनजीवनं पश्यामः, अत्यन्तं दुष्करमस्ति। पेन्सिल्वेनिया मध्ये स्थित्वा आगतवान् अस्ति अस्माकं महोदयः, सः कदाचित् अधिकतया वदेत्। का समस्या अस्ति? तरुणाः जीवितुं न जानन्ति। ड्रग्स् महता प्रमाणेन दृश्यते, आत्महत्यायाः प्रमाणं महता प्रमाणेन अस्ति। अल्पवयस्काः बालाः अपि हननं कर्तुम् उद्युक्ताः भवन्ति। किमर्थं? सन्तुलनं नास्ति इति अर्थः। तेषां हस्ते शस्त्रं दातुं न शक्यते। 6 वर्षपूर्वं घटिता घटना, 6 वर्षीयः वा 6 कक्षायां पठन् वा कश्चन बालः स्वशिक्षकमेव मारितवान्, तस्य हस्ते गन् आगतं मारितवान् सः। किमर्थम्? एतत् नियन्त्रणं नास्ति। मैनेज्मेंट इति विषयं स्वीकृत्य कोटिरूप्यकाणि स्वीकृत्य भाषणं यच्छन्तः जनाः बहवः सन्ति। What should be managed? The world is not knowing about this. किम् अस्ति मैनेजमेंट, किं करणीयमस्ति एक्चुअली? संस्थायाः मैनेजमेंट महाकार्यं न, विद्यमानस्य उद्योगस्य मैनेजमेंट महाकार्यं न। एकां कथां वदामि। कश्चन युवराजः, सः बुद्धिमान् आसीत्, अत्यन्तं शौर्यवान् आसीत्। सः गतवान्, तस्य शिक्षणं पूर्णम् अभवत्। सः शिक्षकम् उक्तवान्, मम शिक्षणं पूर्णम् अभवत्, मम परीक्षा भवितुमर्हति। अस्तु, श्वः भवतः परीक्षा इति अभवत्। सिलेबस् की टैम् टेबल् किमपि नास्ति, गच्छतु श्वः भवतः परीक्षा। एषः खड्गं स्वीकृत्य आगतवान्। वदतु, कति जनान् मारयितुं शक्नोति? अहं 10,000 जनान् मारयितुं शक्नोमि। अस्तु, 6 मासानन्तरं भवतः पुनः परीक्षा, अध्ययनं करोतु इति। युवराजः आश्चर्यान्वितः जातः। वस्तुतः अहं तावत् जनान् मारयितुं शक्नोमि, किमर्थम् एतत्? बहु चिन्तितवान्। कथं शक्यते भो? 10,000 जनानां युगपत् द्रष्टुमेव न शक्नोमि, कथं मारयामि? मम उत्तरं मूर्ख उत्तरमासीत्। नास्ति, तथा नास्ति। पुनः 6 मासानन्तरं परीक्षा अभवत्। सः उक्तवान्, 1000 जनान् मारयितुं शक्नोमि। अस्तु, 6 मासानन्तरं भवतः परीक्षा, गच्छतु अभ्यासं करोतु। शिक्षकः पुनः प्रेषितवान्। 1000 जनाः कथं मारयितुं शक्याः? न भवति तद्। अस्तु, 6 मासानन्तरं सः 100 जनान् उक्तवान्। उत्तमं, भवतः प्रगतिः जायमाना अस्ति। 6 मासानन्तरं भवतः परीक्षा, गत्वा अभ्यासं करोतु। 100 जनाः युगवत् मां कथं ताडयिष्यन्ति? ते परस्परमेव शस्त्राणां घट्टनं करिष्यन्ति खलु। अतः 100 जनाः कदापि मां प्रति न आगमिष्यन्ति। मम उत्तरं दोषे उक्तं, 10 जनान् मारयितुं शक्नोमि। बहु समीचीनं, मासत्रयानन्तरं भवतः परीक्षा, पुनः अभ्यासं करोतु। अनन्तरं सः उक्तवान्, वस्तुतः पश्यामः चेत् 10 जनाः अपि सर्वाभ्यः दिग्भ्यः आगच्छन्ति चेदपि अहं सर्वान् मारयितुं न शक्नोमि, सर्वे मामपि मारयितुं न शक्नुवन्ति। अहं युद्धे एकैकजनं 10 वारं मारयितुं शक्नोमि। 3 मासानाम् अनन्तरम् उक्तवान्, बहु समीचीनम्, इदानीं भवतः सम्यक् प्रगतिः अस्ति, मासत्रयानन्तरं भवतः परीक्षा, गच्छतु अभ्यासं करोतु। तदा एषः शान्ततया उक्तवान्, वस्तुतः शस्त्रशास्त्रशिक्षणम् अहं किमर्थं प्राप्नुवन् अस्मि? जनान् मारयितुं न खलु, मया राज्यरक्षणं करणीयं, मया प्रजाः रक्षणीयाः, मया जनाः मारणीयाः इति नास्ति। यदि युद्धं भवति तर्हि अहं प्रतिकारं कर्तुं शक्नुयाम् इति विहाय अन्यः कोऽपि हेतुः नास्ति मम शस्त्रशास्त्रविद्यायाः। तदर्थं मया महान् दोषः आचरितः। एतत् सर्वं ज्ञात्वा इदानीम् अहम् आत्मनः विषये आत्मविश्वासेन वक्तुं शक्नोमि, आत्मनः रक्षणं कर्तुं शक्नोमि। समीचीनं,
महाराजो भव इति आशीर्वादं कृत्वा तं प्रेषितवान्। किमर्थम् उदाहरणम् उक्तवान् इत्युक्ते मैनेजमेंट इति यः विषयः अस्ति, द बेस्ट मैनेजमेंट ऑफ द यूनिवर्स इज सेल्फ मैनेजमेंट। भगवद्गीता तदेव वदति, भगवद्गीतायाः समग्र सूत्रमेव तत्। अस्माभिः अन्यजनाः मैनेज करणीयाः नास्ति, सः अस्माकम् अधिकारक्षेत्रमपि तद् न। Why should I management anybody else if I can't manage myself? उद्धरेद आत्मनात्मानम् इति भगवान् यद् वदति तद् मैनेजमेंट विहाय अन्यत् किमपि नास्ति। सो मम स्वभावस्य ये केचन दोषाः स्युः, ये केचन गुणाः स्युः, उभयपक्षे अपि तत् सङ्गच्छते। अहम् एकं गुणं जानामि, तस्यापि अहङ्कारेण आत्मानं नाशयितुं शक्नोमि। अहमेकः दुर्गुणवान् अस्मि चेत् दुर्गुणः एव मां नाशयिष्यति। अतः मया दुर्गुणस्यापि संहारः करणीयः, सद्गुणानामपि संरक्षणं करणीयम्। उभयपक्षेपि सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ इति भगवान् यद् वदति, that is the best self management and that is the best management of the universe। अद्य याः समस्याः जगता दृश्यमानाः सन्ति, सम्मुखीक्रियमाणाः सन्ति, तन्मध्ये एषः एकः महान् समस्याविषयः अस्ति। संस्कृतं किं वदति? संस्कृतम् एतदेव वदति, भवान् आत्मनः विषये चिन्तनं करोतु। एते सर्वेपि अंशाः ये उक्ताः सन्ति, अस्माकम् उपनिषत्सु उक्ताः, गीतायाम् उक्ताः, ते सर्वेपि विषयाः उक्ताः सन्ति। उक्तपूर्वाः, बोधितपूर्वाः, आश्रितपूर्वाः, पालितपूर्वाः, अनुभूतपूर्वाः, सर्वविधाः विषयाः तत्र सन्ति। कया भाषया सन्ति? संस्कृतभाषया अस्ति। दैट्स् वै यदि वयम् एताः समस्याः दूरीकर्तुम् इच्छामः, द ओन्ली वेपन् इन् अवर् हैंड इज संस्कृतं। तद् यदि पठामः तर्हि अस्माभिः अन्यत्र कुत्रापि गन्तव्यं नास्ति। भगवद्गीतायाः द्वित्रान् अध्यायान् पठतु। 13 अध्याये सः वदति, एतद् ज्ञानम् इति प्रोक्तम्, अज्ञानं तदतोऽन्यथा। तर्हि किं ज्ञानं? सः 25 बिन्दुः एव वदति, 27 बिन्दवः सन्ति प्रायः तस्मिन् 13 अध्याये। तदेव ज्ञानं। वयं ज्ञानं नाम किं? भिन्नभिन्नप्रकारक डिग्री इति वदन्तः स्मः, तद् न इति वदति सः। भगवान् यद् वदति एतदेव ज्ञानं, तदतिरिच्य अन्यत् सर्वम् अज्ञानम्। डिग्री, उद्योगाः, प्रतिष्ठा, धनम्, एते सर्वेपि अंशाः बाह्यजगत् अनुसरति। अन्तर्जगत् इति यद् वयं वदामः, यस्य अस्माकम् एव सर्वाधिकः सम्बन्धः, that is management, that is managed by संस्कृतम् इति एकः भागः। अपरं पश्यामः, इदानीम् आत्मनः किञ्चित् दूरं गत्वा चिन्तयतु, शरीरभावं चिन्तयतु। शरीरे याः समस्याः सन्ति, तासां समस्यानां निवारणं कथं भवति? रोगाः सन्ति इति चिन्तयतु। रोगाः भिन्नाः, व्याधयः भिन्नाः। रोगाः अपि सन्ति, व्याधयः अपि सन्ति। निराकरणं किं? स्वाभाविकतया एकं डोलो 650 स्वीकरोतु, सुखी भवतु इति वयं वदामः। डोलो 650 सुखिनं करोति वा अस्मान्? न करोति। कासः अस्ति, किं स्वीकुर्मः? एकं कप् सिरप् स्वीकुर्मः। कफ् सिरप् कासस्य औषधमस्ति वा? जगति तले कोऽपि वैद्यः आगत्य वदति चेत् अहं तस्य पादसेवनं करिष्यामि। काससेवनं, कासस्य सिरप् कासस्य औषधं न भवति। तत्र यद् औषधं भवति तद् कासस्य कारणेन यः परिणामः भवति, तं परिणामं केवलम् अवरुणद्धि। एविल्, इन्सिडोल् इत्यादयः गुलिकाः सन्ति, ताः एलर्जि निमित्तं दीयन्ते। शरीरे कदाचित् रेशेस् आगच्छन्ति खलु, एविल् वा इन्सिडोल् वा गुलिका दीयते। सा एंटी एलर्जी गुलिका अस्ति वा? कोऽपि वैद्यः आगत्य वदतु, आजन्म सेवां करिष्यामि निःशुल्कम्। एताः गुलिकाः किं कुर्वन्ति इत्युक्ते, अस्माकं शरीरस्य सेन्सेशन् यद् न्यूरोन् द्वारा मस्तिष्कपर्यन्तं गच्छति तद् ब्लाक् करोति, तावदेव तस्य कार्यं। कण्डूति तदनन्तरमपि भवति, वयं न अवगच्छामः तावदेव। दुष्परिणामः कुत्र भवति? मस्तिष्के भवति, किड्नी उपरि भवति, सेन्सेशन् न भवति इति कारणेन समस्या भवति। कोऽपि वैद्यः जगतितले विद्यमानः आगत्य वदेत् एतद्वयम् एण्टी एलर्जि औषधमस्ति, अहम् आजन्म सेवां कर्तुं शक्नोमि, नास्ति। तर्हि एतेषां शास्त्राणां विषये मम विप्रतिपत्तिः नास्ति, मम ज्ञानमपि नास्ति। अतः तत्क्षणे सुखं प्राप्तव्यमस्ति वा? एकां गुलिकां स्वीकरोतु, शान्तः भवतु, अनुक्षणं शान्तं भवति भवतः। किन्तु तदनन्तरं पुनः सः रोगः यथा न उत्पद्येत तथा भवान् आयुर्वेदस्य आचरणं करोतु।
जगति तले करोना काले सर्वाधिकम् आरोग्यं कैः जनैः लब्धं सर्वेक्षणं कृत्वा भवन्तः ज्ञातुं शक्नुवन्ति। भारतीया वयं लब्धवन्तः। किमर्थं? वयं केवलम् एलोपैथी औषधं न स्वीकृतवन्तः, प्रतिदिनं काढां पीतवन्तः विभिन्नप्रकार। तत् काढा कुतः आगतं? कस्मिन् कः एंड्रयू फॉस लिखितवान्, कः रॉबर्ट लिखितवान्, कः सैम लिखितवान्, कोऽपि लिखितवान्। अस्माकं गृहजनाः अपि प्रायः तद् न पठितवन्तः। सर्वम् अस्माकं ग्रन्थेषु अस्ति, तदेव उपयुक्तवन्तः इति कारणेन अस्माकं जीवनं सम्यक् अभवत्। पोस्ट कोरोना इफेक्ट मध्ये अत्यन्तम् अल्पम् इफेक्ट प्राप्तवान् देशः भारतदेशः अस्ति। एतद् गूगल कृत्वा पश्यन्तु, मम उपरि विश्वासः करणीयः इति अपेक्षा नास्ति। किमर्थम्? अस्माकं ग्रन्थेषु विद्यमानान् अंशान् वयं पालितवन्तः इति कारणेन। ते ग्रन्थाः कस्यां भाषायां? संस्कृते। ड्रग एडिक्शन इति भवतु, रोगः इति भवतु, यत्किमपि चिन्तयतु, एग्रिकल्चर् इति एकः विषयः अस्ति। वयं वदामः अन्ये अन्ये देशाः नाम्नाम् आवश्यकता नास्ति, समृद्धदेशः। किमर्थं? तत्र बहूनि धान्यानि उत्पाद्यन्ते। अस्माकं देशस्य विचारं कुर्मः चेत् पञ्जाब् राज्यमस्ति, सर्वाधिकं गोधूमनिर्माणं तत्र भवति, अत्यन्तम् उत्तमः प्रान्तः इति वयं वदामः। पञ्जाब् राज्यं गत्वा किञ्चित् चर्चां कुर्वन्तु। पञ्जाबतः प्रतिदिनम् एकं रेलयानं गुजरातं गच्छति। तस्य यानस्य नाम अस्ति कैन्सर् एक्स्प्रेस्। यानस्य नाम कैन्सर् एक्स्प्रेस् नास्ति, किन्तु तत्र कैन्सर् पेशेण्ट् एव गच्छन्ति गुजरात् मध्ये चिकित्सां प्राप्तुं। राजस्थानं वा गच्छन्ति तद्। किमर्थं तद्? कारणं तत् सर्वम् उत्तमं धान्यम् उत्पादयितुं महता प्रमाणेन रसायनानाम् उपयोगः भवति। धान्यम् उत्पन्नं, धान्यं यः खादति सोऽपि रोगी भवति। मैक्सिमम कर्करोगः तत्र दृश्यते अस्माभिः। किमर्थम् अभवत्? तेन त्यक्तेन भुञ्जीतः इति त्यक्तम् इति कारणेन समस्या भवति। यदि सः उपनिषदं पठितवान् स्यात् तर्हि सः एवं न करिष्यति। इदानीमपि ग्रामीणभागे बहु दूरं गन्तव्यं नास्ति, अत्रैव लोणेरे समीपे रायगढ मध्ये गच्छतु। बहवः परिवाराः सन्ति केमिकल् रहितं धान्यं प्राप्नुवन्ति। तेषां सम्पूर्णशरीरस्य टेस्टिङ्ग् कुर्वन्तु, उत्कृष्टं शरीरमस्ति। पर्वते विद्यमानानि पर्णानि एव खादन्ति ते, शाकान् एव ते खादन्ति, तत्र उत्पन्नान् तण्डुलान् एव खादन्ति इति कारणेन, रसायनरहितम् इति कारणेन तेषां शरीरे रोगाः न सन्ति। बहून् ग्रामीणान् वृद्धान् वयं प्रष्टुं शक्नुमः, ते जीवने कदापि गुलिकां न खादितवन्तः। आकस्मिकतया अर्धं पेरासिटामोल् खादनीयं भवति चेत् तेन भयेन म्रियन्ते ते। अहं गुलिकां खादितवान्, अहं भरिष्यामि, अहं गुलिकां मरणार्थं न, भवतः तारणार्थं न न न, गुलिकां मारणार्थमेव भवति इति तेषां विश्वासः अस्ति। आजन्म रसायनरहितं जीवनं जीवितवन्तः। कुत्र लिखितमस्ति एतत् सर्वम्? अस्माकं ग्रन्थेषु एव लिखितमस्ति बहुषु अंशेषु। अपरमेकम् उदाहरणं वदामि, आधुनिकं। यथा KGF इत्यादि संस्था अस्ति खलु, श्रुतवन्तः? तत्र खाद्यानि लभ्यन्ते, विशेषतया मांसाहारी वस्तूनि लभ्यन्ते। तादृशी काचित् संस्था अस्ति, ये साम्बार् निर्माणं कुर्वन्ति। दक्षिणभारतीयं साम्बार् इति, इड्ली साम्बार् भवति, तद् साम्बार् वा रसं वा इति सर्वं कुर्वन्ति। तस्याः संस्थायाः प्रमुखः बेङ्गलूरस्थम् एकं युवकम् आहूतवान्। सः उक्तवान्, पश्यतु अस्माकं सेटअप् कथमस्ति, अद्भुतं, कोटिशः रूप्यकाणां यन्त्राणि आसन्। तत्र सः साम्बार् पौडर् निर्माणं करोति, युगपत् मिक्सी, एकस्मिन् समये 50 kg मिश्रणं कर्तुं शक्नोति। तो न, एतत् सर्वं सत्यं चेदपि देर् इस् सम् फाल्ट् इन् मै साम्बार् पौडर्। किं तद् भवान् एकदा चेक् करोतु। एषः गत्वा किञ्चित् परिशीलितवान्, परिशीलनं कृत्वा उक्तवान्, भवान् मां न ताडयति चेत् वदामि। वदतु, न ताडय, भवतः यन्त्रं परिवर्तयतु। भवतः बुद्धिः अस्ति वा नास्ति? कतिचन कोटिरूप्यकाणां यन्त्राणि तानि किमर्थं परिवर्तनीयानि? तर्हि चूर्णं कथं करणीयं? पाषाणे करोतु इति उक्तवान्। पाषाणे किलो कथं करणीयं? तादृशं यन्त्रं निर्मातु इति उक्तवान्। अहं न वदामि, अस्माकं पाकशास्त्रग्रन्थेषु लिखितमस्ति, यदा वयं पाषाणे पेषणं कुर्मः तदा भवान् 1 घण्टापर्यन्तं पेषणं करोति चेदपि पाषाणः उष्णः न भवति। मिक्सर् मध्ये करोतु, अनुक्षणम् उष्णं भवति। भवति वा न वा? अनुभवः अस्ति वा नास्ति? महिलानामपि अस्ति, पुरुषाः अपि गृहे पाकं कुर्वन्ति, तेषामपि अस्ति। उष्णं भवति तत्। यदा उष्णं भवति तदा तेषां टर्मिनालजि मध्ये भवति टेस्ट् नल् पायिण्ट् इति शब्दः अस्ति। नल् पायिण्ट् बाधितः भवति, ओरिजिनल् टेस्ट् न प्राप्यते।
पाषाणेषु यदा वयं पेषणं कुर्मः 1 घण्टा पेषणं करोतु नल् पायिण्ट् बाधितं न भवति इति कारणेन टेस्ट् तथैव रक्षितं भवति। सो उक्तवान् एतदनन्तरं भवतः निर्णयः, भवान् पाषाणस्य घरट्टान् निर्मातु, तत्र करोतु, भवतः पुरातन टेस्ट् प्राप्यते। एतस्य संवादस्य कृते अहं धनं न स्वीकरोमि, एतत्तु अस्माकं भारतीयानां ग्रन्थे निबद्धं ज्ञानं। सः धैर्यं कृतवान्, कम्पनी जनाः कोटिशः रूप्यकाणां यन्त्राणि परिवर्तितवान्, तेन नल् पायिण्ट् युक्तं रुचि तत्त्वं प्राप्तं। सः युवकः यदा मिलितः तेन उक्तम् एतत्। सो अस्माकं ग्रन्थेषु अस्ति महोदय, अहं किमपि नूतनं टेक्नालजि न उक्तवान्। तात्पर्यं नाम जीवनस्य सर्वेषु अङ्गेषु यानि यानि तत्त्वानि सन्ति तानि सर्वाणि तत्त्वानि, सर्वाणि इति वक्तुं कदाचित् अतिशयोक्तिः भवेत्, एक्सागरेशन् भवेत्, किन्तु तेषु बहूनि तत्त्वानि संस्कृतभाषायां सुरक्षितानि सन्ति। यदि तानि तत्त्वानि स्वीकृत्य अस्माभिः पठनं क्रियेत, तद्विषये किञ्चित् चिन्तनं क्रियेत, मम विश्वासः अस्ति जगति तले विद्यमानाः मानवसम्बद्धाः याः समस्याः सन्ति ताः आगामिषु 10 वर्षेषु वयं 50% न्यूनं कर्तुं शक्नुमः। तदर्थं संस्कृतस्य आवश्यकता अस्ति। बहूनि उदाहरणानि तया दृष्ट्या दातुं शक्यानि। अस्मदीयत्वम्, इदानीं वयं सर्वे IIT जनाः बहवः स्मः इति कारणेन उदाहरणं वदामि। IIT दिल्ली छात्रः कश्चन अस्ति, शुभम भारद्वाज इति तस्य नाम। सः जीवने कदापि संस्कृतं न पठितवान्, सम्भाषणशिबिरं कृतवान्, तदा तस्य रुचिः उत्पन्ना, सः तस्य मनसा सन्धि स्प्लिट् साफ्ट्वेर् निर्मितवान्। इदानीं हैदराबादे अस्ति सः भारद्वाजः, एकेन हस्तेन पङ्गुः अस्ति। सन्धि स्प्लिट् साफ्ट्वेर् यत् तेन निर्मितं, यू विल् बि अमेज्ड टु नो यदर्थं हैदराबादस्था काचित् संस्था गतेभ्यः 27 वर्षेभ्यः कार्यं कुर्वती अस्ति सन्धि स्प्लिट् फार्मेशन् साफ्ट्वेर् निमित्तं, यत्र च सर्वे संस्कृतविद्वांसाः सन्ति, येषु बहुभिः राष्ट्रपतिपुरस्कारः प्राप्तः अस्ति, येषां नाम विश्वविख्यातमस्ति, तेषां साफ्ट्वेर् अपेक्षया शुभम भारद्वाजेन निर्मितं साफ्ट्वेर् 17% मैक्सिमम परफेक्ट अस्ति। कथं निर्मितम्? इच्छया निर्मितवान्, सिलेबस् निमित्तं, धननिमित्तं, ग्राण्ट् निमित्तं, पदवी निमित्तं, प्रसिद्धि निमित्तं न निर्मितवान् इति कारणेन हृदयतः निर्मितम् अभवत्। वन हू डू नॉट नो संस्कृत कृतवान्। सामान्यतया उदाहरणरूपेण अहं वदामि, मिताली मुखर्जी, यू कैन गूगल, सा भटनागर पुरस्कार प्राप्तवती। कलकत्तायां गैनकोलॉजिस्ट आसीत्, आयुर्वेद गैनकोलॉजिस्ट। भटनागर पुरस्कारः यंग साइंटिस्ट अवार्ड, इट्स अ प्रेसिडेंट अवार्ड। तस्याः गुरुः उक्तवान्, भवती रिसर्च करोतु, PhD करोतु, विषयः जेनेटिक्स्, गैनकोलॉजी एंड आयुर्वेदा। मिताली मुखर्जी शिरः गृहीत्वा उपविष्टवती, कारणं जेनेटिक् कन्सेप्ट् एव नासीत् तस्मिन् समये आयुर्वेदकाले। जेनेटिक् कन्सेप्ट् तु 1952 मध्ये कोइन अप् अभवत्। तर्हि कथं भवति? अस्तु, ऐ टेक् अ चैलेंज। सा वर्षे चतुष्टयं संस्कृतं पठितवती मिताली भगिनी। सम्यक् प्रामाणिकं संस्कृतं पठित्वा सुश्रुतसंहिता, चरकसंहिता, अष्टाङ्गहृदयं, माधवनिधानं सर्वान् ग्रन्थान् पठितवती। तया दृष्ट्या चिन्तनं कृतवती। अनन्तरं सा स्थापितवती, जीन्स् आर् नाट् मियर् अ कॉम्बिनेशन ऑफ ATCG, एडेनिन् ग्वानिन् थायमिन् साइटोसिन्, बट दीस् आर् दि परफेक्ट कॉम्बिनेशन ऑफ वात, पित्त एंड कफ। शी प्रूव्ड इट। तदनन्तरं विश्वे एका नूतना शाखा आरब्धा, तस्याः शाखायाः नाम अस्ति आयुर्जिनोमिक्स्। According to best of my knowledge, more than 550 universities of the world, this subject is being taught, is being researched on. एका युवती एकं ग्रन्थं पठित्वा किञ्चित् प्रगतिं परिश्रमं कृतवती। मिराकल् हैपन्ड। अस्माकं मुम्बैनगरस्थः युवकः, अस्माकं प्रायः सर्वेषां सुपरिचितः स्यात्, राधाकृष्ण पिल्लै, भवान् जानन् स्यात् तं। राधाकृष्ण पिल्लै सामान्य BCom छात्रः आसीत् तस्मिन् काले। अनन्तरं सः MBA कृतवान्। तद् कृत्वा वर्षद्वयं सम्यक् अध्ययनं कृत्वा सः कौटिल्य अर्थशास्त्रं, चाणक्यस्य अर्थशास्त्रं डीकोड् कृतवान्, एकं पुस्तकं लिखितवान्। तस्य पुस्तकस्य नाम अस्ति कॉर्पोरेट चाणक्य। भारतस्य सर्व रेल्वे स्टेशन मध्ये उपलब्धमस्ति। द बेस्ट सेल अवार्ड प्राप्तवान् प्रथमवर्षे। 13 भाषाभिः तस्य अनुवादः अभवत्, सर्वं बेस्ट सेल् अस्ति। सः तत्र यं विषयम् उपस्थापयति, इट् इस् शॉकिंग फॉर नॉर्मल पीपल।
कारणं कदापि तस्य अध्ययनं जनैः न कृतं। कौटिल्य अर्थशास्त्रमिति लेखितुं जनाः कष्टम् अनुभवन्ति, बहूनि संयुक्ताक्षराणि सन्ति इति कारणात्। किन्तु राधाकृष्णः यदा तत् डिकोड् कृतवान्, नौ इस् दि बेस्ट् सेल्। सि एकः एव विषयः, अस्मदीयः विषयः, कुतश्चित् बहिर्गत्वा तेन किमपि न कृतम्। अस्मदीयं ग्रन्थम् अपेक्षितप्रमाणेन डिकोड् कृतवान् इति कारणेन अद्य तस्य सर्वस्य बोल्बाला अस्ति। डॉक्टर महादेवन् इंडियन इंस्टिट्यूट ऑफ मैनेजमेंट बेंगलोर मध्ये डीन आसीत्, इदानीं पुण्यपत्तने VC अस्ति। मैनेजमेंट थ्रू भगवद्गीता इति विषयं स्वीकृत्य सहस्राधिक लेक्चर्स् बहुषु देशेषु कृतवान्। कुतः आगतः विषयः? बहिर्भागतः आनीतः वा? कुतः? अस्माकमेव विषयः। कृषिशास्त्रं, भारतीयं कृषिशास्त्रं द बेस्ट्, तथा प्रैक्टिस करणीयं तावदेव। तत्र भवन्तः अस्तु भारतीयकृषिं करोमि, मध्ये तत्र अन्यदेकं केमिकल् स्थापयामि, तद् न चलति, यूरिया न स्थापनीयम्, अन्यथा समस्या भवति। भारतीयचिन्तनं भारतीयचिन्तनम् इत्यस्य कः अर्थः? अस्माकं ग्रन्थे विद्यमानं चिन्तनं तावदेव। तत्सर्वं चिन्तनं संस्कृतभाषायाम् अस्ति इति कारणेन यदा वयं पुनः तान् सर्वान् अंशान् डिकोड् कुर्याम तदा अस्मदीयत्वं बहिरागच्छति। अस्माकं सर्वेषाम् एकम् अस्तित्वम् अस्ति वा नास्ति? शरीररूपेण नामरूपेण एकम् अस्तित्वं तद् अल्पं, भारतीयत्वरूपेण अस्माकं सर्वेषाम् एकम् अस्तित्वम् अस्ति। तो यदि अहं भारतीयः तर्हि मयि भारतीयत्वं खलु स्यात्। पुष्पे पुष्पत्वं न भवति इति शक्यते वा? नारिकेले नारिकेलत्वं न भवति इति शक्यते वा? भारतीयत्वम् अस्ति इति पृच्छति चेत् अस्माकं ग्रीवा एवमपि न गच्छति। 60% वयम् अधः पश्यन्तः भवामः। भारतीये कियता प्रमाणेन भारतीयत्वम् अस्ति? तर्हि भारतीयत्वम् इत्यस्य नार्म्स् किम्? ये जनाः विदेशं गच्छन्ति तेषाम् अनुभवान् ते उक्तवन्तः। अहं तु विदेशं न गतवान्। ते वदन्ति इफ् यु आर् इण्डियन् यु मस्ट् नो गीता। तदा एषा 30 डिग्री अधः गच्छति। दट् वास् नाट् इन् मै सिलेबस्। If you are Indian, you must know yoga 60 degree. That was not part of my syllabus. If you are Indian, you must know Sanskrit 90 degree. Puna upari evana agachati saha. The same answer. It was not a part of my syllabus. Actually, etat trayam kadapi bharatiyanam syllabus part na asit. अद्य तद् कुत्रचित् गतम् इति कारणेन, जीवनतः गतम् इति कारणेन वैदेशिकाः अपि भारतीयान् यन् नार्म् स्वीकृत्य पश्यति तत्र वयं फिट् न भवामः। तर्हि भारतीयेषु अस्मासु भारतीयत्वं यदि आनेतव्यं तर्हि तस्य एकमात्र उपायः संस्कृतं। कश्चन अत्यन्तं ज्येष्ठः जनः समाजचिन्तकः सः उक्तवान्, देर् इस् वेरि सिम्पल् फार्मुला, इंडियन्स् प्लस संस्कृतम इज इक्वल टू भारतीयाः। बहु स्पष्टं। यदा अहं तत् समीकरणं श्रुतवान्, इट वास् शॉकिंग बट इट वास् अपीलिंग टू इंडियंस, रादर इंडिया प्लस संस्कृतम इज इक्वल टू भारतम। वेरी ट्रू, संशयः एव नास्ति। यत्र यत्र अस्माकं जीवने भारतत्वं भारतीयत्वम् आवश्यकं, संस्कृतं विना तत् पूर्णतां प्राप्तुं न शक्नोति। सः ग्रन्थेषु लिखितः विषयः भवतु, ग्रन्थेषु अलिखितः वा विषयः भवतु, यदि भारतीयत्वम् अस्माभिः प्राप्तव्यं तर्हि संस्कृतं विना मार्गान्तरं नास्ति इति कारणेन संस्कृतम् इस् रियलि अ नीड् आफ् टुमारो। अस्मासु संस्कृतज्ञेषु संस्कृतज्ञत्वम् अल्पं वा महत्त्वं न भवति। सर्वेषु अहं निवेदयितुम् इच्छामि, कृपया संस्कृतेन किञ्चित् वा वदन्तु। कुत्र वक्तव्यं कुत्रापि वदन्तु, कापि समस्या नास्ति। कोऽपि न विरुध्यति, कोऽपि न उपहसति। अकस्मात् द्वित्राः युवकाः एकत्र सन्ति, तेषाम् उपहासबुद्धिः अस्ति, उपहसेत्, किन्तु ते पश्चात्तापम् अवश्यम् अनुभविष्यन्ति इत्यत्र संशयः नास्ति। ओहो, अहं तं संस्कृतजनम् उपहसितवान् इति कदाचित् एकसप्ताहानन्तरमपि उपहासं कुर्युः ते। अनुभवः एषः अस्ति, कोऽपि न उपहसति, पृच्छति अहं कथं पठितुं शक्नोमि वदतु। ऐ नेवर् हैड संस्कृतम् एज माय सब्जेक्ट, प्लीज टीच मी। दे विल बेग फॉर दैट, आई एम श्योर। तद् कदा संभवति? यदा संस्कृतम् उपलब्धं भवति। अभ्यासक्रमेषु उपलब्धं भवेत्, पुस्तकरूपेण उपलब्धं भवेत्, त्यजतु, तत् सर्वम् अस्मदधीनं न। अस्माकं समीपे किमस्ति?
देवेन दत्ता वाक् अस्ति खलु, तत्र सा उपलब्धा भवितुमर्हति वा न? वयं यदा परस्परं मिलेम तदा संस्कृतेन सम्भाषणं कुर्याम इति चिन्तयतु. वी मेड संस्कृतम अवेलेबल फॉर द सोसाइटी. दैट इज द बिग डीड ऑफ अवर लाइफ. अतः अस्माभिः संस्कृतेन सम्भाषणं कृतं चेदपि संस्कृतम् उपलब्धं भवेत्. तद् शुद्धं वा अशुद्धं वा अल्पं वा महत् वा योग्यं वा अयोग्यं वा सः अवगच्छति वा नावगच्छति वा इति सर्वे प्रश्नाः द्वन्द्वातीतो भव इति केटेगरी मध्ये आगच्छति. चिन्ता नास्ति, वदतु. अन्तिमम् एकम् उदाहरणम् उक्त्वा उपसंहरिष्यामि. श्रीकान्तः इति कश्चन आसीत् नागपुरे, दिवङ्गतः वर्षद्वये पूर्वं. मम मित्रं सः. श्रीकान्तस्य कथनमासीत्, मम सः वदति स्म, मेरे दिमाग में भूसा भरा पड़ा है, मम बुद्धिः नास्ति, अहं जानामि, वयमपि जानीमः. सः पठितुं सर्वं न शक्नोति, दशमीकक्षां न उत्तीर्णवान् जीवने, एतस्मिन् जन्मनि न शक्नोमि इति सः जानाति स्म. अत्यन्तं कष्टेन जीवनं जीवितः. कुल्फी विक्रयणं करोति स्म, चाक्लेट् बिस्किट् भरणी स्वीकृत्य विक्रयणं करोति स्म. तथा एक भरणीं विक्रीणीते 5 रूप्यकाणि प्राप्नोति. 20 भरणीनां विक्रयणं भवति चेदपि 100 रूप्यकाणि प्राप्नोति. स एव तस्य आयः, तेन जीवनं चालयति स्म श्रीकान्तः. किन्तु श्रीकान्तः निर्लज्जः आसीत् संस्कृतस्य विषये. स यदा मार्गेण भ्रमति तदा मनसा सततं स्मरणीयं. श्रीकान्त भवान् मूर्खः अस्ति, किमर्थं मार्गेण गायति? बालिकायाः पृष्ठतः फिल्म् गीतं न गायामि, मम मातुः गीतं गायामि इति वदति स्म अभिमानेन. वयं बहुवारं डबल् सीट् गतवन्तः श्रीकान्तेन सह. सङ्कोचः नासीत्. कुल्फी विक्रयणसमये सः संस्कृतेनैव सम्भाषणं करोति स्म. अनेकवारं मम गृहस्य समीपे तस्य तत् कुल्फी स्टाल् आसीत् इति कारणेन जानामि. आगच्छन्तु कुल्फी खाद्यं खादन्तु इति वदति स्म निर्लज्जतया. कुल्फी विक्रयणम् इति मोहः न, अहं संस्कृतार्थं तदेव कर्तुं शक्नोमि यतोहि मम मस्तके भूसा अस्ति इति वदति स्म. जनाः श्रीकान्तस्य संस्कृतं श्रोतुं तस्य समीपम् आगच्छन्ति, 10-15 निमेषान् यावत् निःशुल्कं संस्कृतं शृण्वन्ति, एकस्मिन् समये 10 कुल्फी खाद्यानि स्वीकृत्य गच्छन्ति. एतावत् भवान् श्रावितवान्, बहु सम्यक् अस्ति, ददातु, सर्वेषां कृते नयामि. मया दृष्टः, स्वनेत्राभ्यां दृष्टः विषयः एषः. श्रीकान्तस्य समीपे अन्यः कश्चन कुल्फी विक्रेता आसीत्, तस्य 50 कुल्फी अपि विक्रीता न भवति स्म. श्रीकान्तेन अनेकवारं बहुषु दिनेषु 2 वारं कुल्फीपात्रं पूरयित्वा आनीतमस्ति, तदपि अस्माभिः दृष्टं. तो निर्लज्जता अनावश्यकस्थानेषु न, एतादृशस्थाने आवश्यकम्. अत्र लज्जाशब्दस्य सङ्कोचः इति सुन्दरः शब्दः अस्ति. संस्कृतसम्भाषणविषये वयं निस्सङ्कोचिनः यदि भवेम, अस्माभिः एतस्य जन्मनः सार्थकं कृतम् इति कथने अतिशयोक्तिर्नास्ति. भवतः सर्वान् अपि संस्कृतबन्धून् अहं सप्रश्रयं निवेदयितुम् इच्छामि. प्लीज़ मेक दि संस्कृत अवेलेबल. कुत्र? अस्माकं वचनेन. यत्र यत्र गच्छामि तत्र संस्कृतेन वदामि. तावदेकं कुर्मः चेदपि वयं महत् साधयितुं शक्नुमः इत्यत्र संशयः नास्ति. भवन्तः माम् अत्यन्तं शान्ततया श्रुतवन्तः. प्रसादमहोदयः, प्रणवः मामत्र आहूतवन्तौ उभौ अपि. अतः सर्वेभ्यः भवद्भ्यः मम धन्यवादान् वितरामि. पुनः अग्रे वयं संस्कृतेनैव सम्भाषणं कुर्वन्तः अवश्यं मिलेम इति विश्वासं प्रकटय्य पुनः सर्वान् नत्वा मम वाणीम् अत्रैव विरमामि. वदतु संस्कृतं, जयतु भारतम्.